एकादशस्कन्धः अथ त्रिंशोऽध्यायः 30th chapter राजोवाच ततो महाभागवत उद्धवे निर्गते वनम् द्वारवत्यां किमकरोत् भगवान् भूतभावनः राजोवाच ततो महाभागवता उद्धवे निर्गते वनम् द्वारवत्यां किमकरोत् भगवान् भूतभावनः ब्रह्मशापोपसंसृष्टे स्वकुले यादवर्षभः ब्रह्मशापोपसंसृष्टे स्वकुले यादवर्षभः ब्रह्मशापोपसंसृष्टे स्वकुले यादवर्षभः सर्वनेत्राणां तनुं स कथमत्यजत् प्रेयसी सर्वनेत्राणां तनुं स कथमत्यजत् प्रेयसी सर्वनेत्राणां तनुं स कथमत्यजत् ब्रह्मशापोपसंसृष्टे स्वकुले यादवर्षभः प्रेयसी सर्वनेत्राणां तनुं स कथमत्यजत् द्रष्टुं नयनमबला यत्र लग्नं न शेकुः अत्यादृष्टं नयनमबला यत्र लग्नं न शेकुः प्रत्याकृष्टं नयनमबला यत्र लग्नं न शेकुः परिवाविष्टं न सरति ततः यत्सताम् आम्ललग्नम् यत्सदात्मलग्नं कर्णाविष्टं न सरति ततः यत्सदात्मलग्नम् वाचां जनयति रतिं किं पुमानं कवीनाम् श्रीवाचां जनयति रतिं किं नुमानं कवीनाम् यच्छ्रीवाचां जनयति रतिं किं नुमानं कवीनाम् जिष्णोर्युधिरथगतं यच्च तत्साम्यवीयुः स्वादिष्णोर्युधिरथगतं यच्च तत्साम्यवीयुः स्वादिष्णोर्युधिरथगतं यच्च तत्साम्यवीयुः प्रत्याकृष्टं नयनमबला यत्र लग्नं न शेकुः कर्णाविष्टं न सरति ततः यत्सतामात्मलग्नम् यच्छ्रीर्वाचां जनयति रतिं किं नुमानं कवीनाम् दृष्ट्वा जिष्णोर्युधिरथगतं यच्च तत्साम्यवीयुः ऋषिर्वाच दिव्यन्तरिक्षे च महोत्पातान् समुत्थितान् महोत्पातान् समुत्थितान् दिव्योऽन्तरिक्षे च महोत्पातान् समुत्थितान् कृष्णोऽसीनान् सुधन्वायां कृष्णः प्राह यदूनिदम् ऋषिवासीनां सुधर्मायां कृष्णः प्रायदोनिदम् ऋषिवासीनां सुधर्मायां कृष्णः प्रायदोनिदम् ऋषिर्वाचा दिविभव्यन्तरिक्षे च महोत्पातान् समुत्थितान् ऋषिवासीनां सुधर्मायां कृष्णः प्रायदोनिदम् महोत्पातात् पार्वत्यां यमकेतवः घोरमहोत्पातात् पार्वत्यां यमकेतवः
न स्थेयम् अत्र नो यदु पुङ्गवाः अत्र नो यदु पुङ्गवाः यत्र यदु पुङ्गवाः एते घोरा महापासाद्वारज्ञानमहेतवः मुहूर्तमपि न स्थेयम् अत्र नो यदु पुङ्गवाः स्त्रियो बालाश्च वृद्धाश्च शङ्कोद्धारम् प्रजन्वितः स्त्रियो बालाश्च वृद्धाश्च शङ्कोद्धारम् प्रचलितः प्रभासं यास्यामः यत्र प्रत्यक् सरस्वती यत्र प्रत्यक् सरस्वती यास्यामः यत्र प्रत्यक् सरस्वती वृद्धाश्च शङ्खोद्गारम् प्रचलितः वयं प्रभासं यास्यामः यत्र प्रत्यक् सरस्वती तत्राभिषिच्य शुचय उपोष्य समाहिताः पूजयिष्यामः तपनालेपनार्हणैः पूजयिष्यामः चमनालेपनार्हणैः तत्राभिषिच्य शुचया उपोष्य समाहिताः देवता पूजयिष्यामः चमनालेपनार्हणैः ब्राह्मणां महाभागान् कृतस्वस्य जना वयम् ब्राह्मणास्तु महाभागान् कृतस्वस्य जना वयम् ब्राह्मणास्तु महाभागान् कृतस्वस्य जना वयम् हिरण्यवासोभिः गज अश्वरथवेश्मभिः हिरण्यवासोभिः गज अश्वरथवेश्मभिः हिरण्यवासोभिः गज अश्वरथवेश्मभिः ब्राह्मणास्तु महाभागान् कृतस्वस्य जना वयम् हिरण्यवासोभिः गज अश्वरथवेश्मभिः शक्यरिष्टग्नः मङ्गलायनमुत्तमम् जगवां पूजा भूतेषु परमो भवः भूतेषु परमो भवः भगवान् पूजा भूतेषु परमो भवः मङ्गलायनमुत्तमम् भगवान् पूजा भूतेषु परमो भवः समाकर्ण्य यदुवृद्धा मधुद्विषः विरुक्तीर्य प्रभासं भगवतादिष्टं यदुदेवेन यादवाः भगवतादिष्टं यदुदेवेन यादवाः भगवतादिष्टं यदुदेवेन यादवाः परमया भक्त्या सर्वश्रेयोपबृंहितम् परमया भक्त्या सर्वश्रेयोपबृंहितम् परमया भक्त्या सर्वश्रेयोपबृंहितम् तस्मिन् भगवतादिष्टं यदुदेवेन यादवाः चक्रः परमया भक्त्या सर्वश्रेयोपबृंहितम्
ततस्तस्मिन् महापानं पपुरेणकं मधु ततस्तस्मिन् महापानं पपुरेणकं मधु ततस्तस्मिन् महापानं पपुरेणकं मधु भ्रंशितधियः यद्रवैर्भ्रश्यते मतिः ततस्तस्मिन् महापानं पपुरेणकं मधु दिशविभ्रंशितधियः यद्रवैर्भ्रश्यते मतिः महापानाभिमत्तानां वीराणां दृप्तचेतसाम् महापानाभिमत्तानां वीराणां दृप्तचेतसाम् महापानाभिमत्तानां वीराणां दृप्तचेतसाम् माया विमूढानां संघर्षस्तु सुमहान् अभूत् माया विमूढानां संघर्षान् सुमहान् अभूत् कृष्णाय विमूढानां संघर्षान् सुमहान् अभूत् महापानाभिमत्तानां वीराणां दृप्तचेतसाम् कृष्णमाय विमूढानां संघर्षान् सुमहान् अभूत् युयुधुः क्रोधसंरब्धा वेलायामाततायिनः गदाभिः तोमरष्टिभिः युयुधुः क्रोधसंरब्धा वेलायामाततायिनः गदाभिः तोमरष्टिभिः पताकैरथकुञ्जरादिभिः पताकैरथकुञ्जरादिभिः गोभिर्महिषैर्नरैरपि मेत्याश्वतरे सुदुर्बदा तद्भिरिवद्विपावने रूढमत्सरो युधिरूढमत्सरो प्रद्युम्नसाम्बो भोजो अनिरुद्ध सत्यकी संग्रामजितौ सुदारुणौ सुमित्रासुरतौ समीयतुः प्रद्युम्नसाम्बो सुभद्रसङ्ग्रामचितो सुदारुणौ गदो सुमित्रासुरथो समीयतुः निषटोन्मुखादयः निषटोन्मुखादयः अन्ये च ये निषटोन्मुखादयः
सहस्रजिद्भानुमुख्याः पुण्यमासाद्यमदन्धकारिता मुकुन्देन विमोहिता वृषम् सहस्रजित्सतजिद्भानुमुख्याः अन्योन्यमासाद्यमदान्धकारिता जगत्कर्मकुञ्जेन विमोहिता वृषम् वृष्णिकभोजनत्वता माधुरशूरसेनाः कुकुरा कुन्तयश्च ततस्तेत विसृज्य सौहृदम् पुत्र अयुध्यन् पितृभिः भ्रातृभिश्च दौहित्रपितृव्यमातुलैः मित्रैः सुहृदसुहृद्भिः याति स्वहज्ञातय एव मूढाः पुत्रा अयोग्यं पितृभिः भ्रातृभिश्च स्वस्त्रीयदौहित्रमातुलैः मित्राणि मित्रे सुहृदः सुहृद्भिः नातीं स्वहज्ञातय एव मूढाः क्षीयमानेषु भज्यमानेषु दन्वसु क्षीयमानेषु भज्यमानेषु धन्वसो सर्वेषु क्षीयमानेषु भज्यमानेषु धन्वसो क्षीयमानेषु मुष्टिभिर्जह्रुरेरकाः सर्वेषु क्षीयमानेषु मुष्टिभिर्जह्रुरेरकाः सर्वेषु क्षीयमानेषु मुष्टिभिर्जह्रुरेरकाः सर्वेषु क्षीयमानेषु भज्यमानेषु धन्वसो शस्त्रेषु क्षीयमानेषु मुष्टिभिर्जह्रुरेरकाः नमः श्रीहरये नमः गोपिका जीवनस्मरण